अनुमानं प्रभृतिः तच्च अनुमानं पक्षसाध्ययोः सम्बन्धमात्रविषयकं सम्बन्धः अतिमितौ इति उक्तम्। इदानीम् अवयवाः उच्यन्ते। यस्तु प्रतिपन्नमर्थं परम् अनुमानेन प्रतिपिपादयिष्यति तेन साधनं प्रयोक्तव्यं। कश्चन पर्वते वह्निः अस्ति इति जानाति, पर्वते वह्निः अस्ति इति जानाति, ततः परं सः किं करोति? स्वेन प्रतिपन्नम् अर्थं प्रतिपिपादयिष्यति, अन्यं प्रति प्रतिपादनं कर्तुम् इच्छति। तदर्थं सः किं करोति? किञ्चित् प्रयुङ्क्ते प्रतिपिपादयिष्यति, तेन पुरुषेण साधनं प्रयोक्तव्यम्। साधनं नाम वाक्यं वाक्यं प्रयोक्तव्यं। येन वाक्येन तस्य अनुमानबुद्धिरुत्पद्यते तत् साधनमुच्यते। येन वाक्येन यस्य अनुमानबुद्धिः उत्पद्यते, अनुमानबुद्धिर्नाम नैयायिकमतरीत्या परामर्शः। एतेषां मतरीत्या अनुमानबुद्धिः इत्यस्य व्याप्तिज्ञानं पक्षधर्मता ज्ञानम् इति। अहम् इतोपि स्पष्टतया वदामि। अहं पर्वतः वह्निमान् इति जानामि, अन्यस्मै पर्वतो वह्निमान् इति प्रतिपादयितुम् इच्छामि। तदर्थं वाक्यानि प्रयुञ्जे। तानि वाक्यानि श्रूयन्ते चेत् परस्य पुरुषस्य व्याप्तिज्ञानं पक्षधर्मता ज्ञानं च जायते। ततः तस्य अनुमितिः भवति। नैयायिकमते तु किम् उच्यते? ततः तस्य परामर्शो जायते। तत्र व्याप्तिज्ञानं पक्षधर्मता ज्ञानं तदनन्तरं विशिष्टपरामर्शः कश्चन स्वीकर्तव्यः इति नैयायिकमतं। प्राभाकरमते तु विशिष्टपरामर्शः अतिरिक्तः न स्वीक्रियते। व्याप्तिज्ञानं पक्षधर्मता ज्ञानं एतावदेव अलम् इति ते वदन्ति इति स्थितिः। इदं मनसि प्रथमतः धर्तव्यं। तत्र न्यायः इति उच्यते किल। न्यायः नाम महावाक्यं, तस्य लक्षणं, तस्य अवयवाः भवन्ति इति तु नैयायिकप्रक्रिया। परन्तु न्यायस्य विषये सूत्रेषु अपि नोक्तं। 16 पदार्थेषु न्यायः इति पदार्थः नास्ति, अवयवाः एव सन्ति। न्यायः पृथक् नोक्तः, अवयवसमूहः न्यायः अन्यदेतत्, परन्तु अवयवानां विषये एव तत्र उक्तमस्ति। सोऽयं परमो न्यायः इति भाष्ये न्यायशब्देन अनुमानम् उक्तम्। अत्रापि न्यायविषये किमपि नोच्यते, अवयवानां विषये उच्यते। तच्च पञ्चतयं केचित् द्वयमन्ये वयं त्रयम् उदाहरणपर्यन्तं यद्वोदाहरणादिकम् इति। तत्र केचन वदन्ति पञ्चतयं, पञ्च अवयवाः वर्तन्ते इति केचन वदन्ति। अन्ये द्वयं, बौद्धाः उदाहरणम् उपनयः इति द्वयमेव अपेक्षितम्। अनन्तरं पर्वतो वह्निमान् इति तु अर्थात् ज्ञायते। उदाहरणवाक्येन व्याप्तिः ज्ञायते। यो धूमवान् स वह्निमान् इति उदाहरणवाक्यं, तेन व्याप्तिः ज्ञायते। तथा च अयम् इति वाक्येन पक्षधर्मता ज्ञायते। व्याप्तिपक्षधर्मताभ्यां ज्ञाताभ्यां पर्वतः वह्निमान् इति तु अर्थादेव ज्ञायते। तत्किमर्थं वक्तव्यं? निगमनवाक्यं मास्तु इति तेषाम् आशयः। परन्तु वयं न स्वीकुर्मः, वयं न मीमांसकाः, वयं त्रयम्। अर्थादेव भवति चेत् इदं वाक्यद्वयमपि नापेक्षितम् इति। त्रयम् इति प्राभाकराणाम् अपि वाच्यते। त्रयं वयं नाम भाट्टानां विषये उच्यते। प्राभाकराणां विषये अहं न जानामि, तत्र किमपि अयं वदति वा पश्यामि। वयं त्रयम् उदाहरणपर्यन्तं यद्वा उदाहरणादिकं, प्रतिज्ञा हेतु उदाहरणानि स्वीकर्तुं शक्यन्ते, अथवा उदाहरणम् उपनयः निगमनं च स्वीकर्तुं शक्यन्ते। तत्र हेतोः केचन अंशाः ज्ञातव्याः भवन्ति। हेतोः केचन अंशाः ज्ञातव्याः भवन्ति। के ते अंशाः? पक्षसत्वं, सपक्षसत्वं, सपक्षो नाम दृष्टान्तः, सपक्षसत्वं, विपक्ष असत्वं, विपक्षो नाम विपरीतदृष्टान्तः, तत्र असत्वं, बाधरहितत्वं, सत्प्रतिपक्षरहितत्वम् इति पञ्चरूपाणि तत्र अपेक्षितानि। तानि रूपाणि प्रतिज्ञा हेतु उदाहरणैरेव ज्ञायन्ते, अथवा उदाहरण हेतु निगमनैः ज्ञायन्ते। तर्हि पञ्च अवयवाः नापेक्षिताः इति एतेषाम् अभिप्रायः। परन्तु नैयायिकाः वदन्ति
यावता अवयव समुदायेन पक्षसत्वादि पंचरूपाणि पक्षसत्वादीनि पंचरूपाणि ज्ञायन्ते तावन्तः अवयवा एव तत्र अपेक्षिताः अधिकः अवयवः नापेक्षितः इति नास्ति ते वदन्ति कुतः जिज्ञासाक्रमेण अभिधानम् इति तैरुक्तं तत्र मध्यस्थः पृच्छति को वह्निमान् पर्वतो वह्निमान् कुतः धूमात् कथमस्य गमकत्वं व्याप्ति प्रदर्शनं क्रियते तदर्थम् एवं रीत्या जिज्ञासाक्रमेण अभिधानं भवति इति कृत्वा तत्र पक्षसत्वादीनि रूपाणि लभ्यन्ते चेत् अलमिति न वक्तव्यम् इति नैयायिकानाम् आशयः अक्षपादीयास्तावत् प्रतिज्ञा हेतु उदाहरण उपनय निगमनैः पंचावयवं साधनं मन्यन्ते साधन शब्देन अत्र न्यायवाक्यम् उच्यते वाक्यम् उच्यते महावाक्यम् उच्यते अनित्य शब्दः इति प्रतिज्ञा साध्य निर्देशः प्रतिज्ञा शब्दः अनित्यः इति प्रतिज्ञा कृतकत्वाद् इति हेतुः कृतकत्वं नाम कार्यत्वं यत् कृतकं तद् अनित्यं दृष्टं यथा घटादि इति उदाहरणवाक्यं कृतकश्च शब्दः इति उपनयः कृतकश्च शब्दः इति वाक्येन पक्षधर्मत्वम् उच्यते तस्माद् अनित्य इति निगमनं तस्मात् शब्दः अनित्यः इति निगमनम् अयं तु अतिविस्तरः गतार्थ इति मन्वानाः सौगताः द्यवयवम् उदाहरण उपनयात्मकं मन्यन्ते सौगतास्तु उदाहरणम् उपनयं च स्वीकुर्वन्ति उदाहरण उपनयात्मकं साधनं मन्यन्ते न्यायं मन्यन्ते स्मर्यमाण नियमं हि लिंगं साध्य धर्मिणि अनुसंधानस्य स्वयमेव लिंगी बुद्धिः जायते उत्पद्यते लिंग इति पाठः अस्ति लिंगी बुद्धिः जायते पश्यतु उदाहरणवाक्ये नियमः लब्धः उदाहरणवाक्येन नियमो नाम व्याप्तिः लब्धा अनन्तरं व्याप्तेः स्मरणं भवति शब्दात् शाब्दबोधो भवति अनन्तरं स्मरणं भवति एतादृश व्याप्तिविशिष्टं लिंगं हेतुः साध्यधर्मिणि कश्चन अनुसन्दधाति साध्यधर्मिणि नाम साध्यं यस्मिन् धर्मिणि वर्तते तत् साध्यधर्मी पक्षः पक्षे व्याप्तिविशिष्टः हेतुः यदि अनुसन्धीयते उपनयवाक्येन अनुसन्धीयते चेत् वह्नि व्याप्तिविशिष्टं धूमाख्यं लिंगं पर्वते अस्ति वह्नि व्याप्तिविशिष्टं धूमाख्यं लिंगं पर्वते अस्ति तर्हि साध्यधर्मज्ञान सम्पादनार्थम् उपनयः अपेक्षते इति वा एवं धर्मिण उपनयः अपेक्षते व्याप्तिविशिष्टः हेतुः पक्षे अस्ति इति ज्ञानार्थम् उपनयः अपेक्षते वह्निना व्याप्यः धूमः पर्वते अस्ति इति ज्ञायते चेत् पर्वते वह्निरस्ति इति स्वयमेव ज्ञायते तदेव वदति यत् कृतकं तत् अनित्यम् उदाहरणं कृतकत्वस्य अनित्यत्वेन व्याप्तिनेमं स्मारयित्वा कृतकत्वम् अनित्यत्वेन व्याप्तिविशिष्टम् इति स्मारयित्वा कृतकश्च शब्दः इति उपनयमात्रे कृते शब्दः कृतकश्च शब्दः इति उपनयमात्रे कृते शब्दस्य अनित्यत्वम् अवगम्यते एव इति कृतम् अवयवान्तरैः तर्हि अवयवान्तराणि नापेक्षितानि एवं तु अत्यन्त साकाङ्क्षमेव वाक्यं क्लेशगम्यार्थं भवति इति त्रयवयवेव युक्तं तत्र वदति अत्यंत साकांक्षं वाक्यं सौगतमतं न स्वीकर्तव्यं कुतः व्याप्तिः उदाहरणेन लभ्यते व्याप्तिविशिष्टं लिंगं पक्षे वर्तते इति उपनयेन लभ्यते व्याप्तिविशिष्टं लिंगं पक्षे वर्तते इति उपनयेन लभ्यते तर्हि अवयवान्तराणि कुतः अवयवान्तराणि इति तेन पृष्टं सौगतेन अयं पृच्छति ग्रन्थकारः वाक्यम् अत्यन्त साकांक्षं भवति वाक्यद्वयम् अस्ति वाक्यद्वयेन भवतां किं लब्धं वह्नि अनित्यत्व व्याप्ति विशिष्ट कृतकत्वं शब्दे पक्षे अस्ति इति ज्ञातं तदनन्तरं शब्दे अनित्यत्वम् अस्ति इति अस्माभिः कल्पनीयं यतः अत्यन्त साकांक्षं वाक्यं क्लेशगम्यार्थं शब्दः अनित्यत्ववान् इति तु क्लेशेन ज्ञातव्यम् अतः
अन्योपि अवयवः स्वीक्रियताम् अनित्यशब्दः कृतकत्वात् यद् अनित्यं यत् कृतकं तद् अनित्यं यथा घटादि इति उदाहरणपर्यन्तं साधनं सर्वत्र वार्तिककारः प्रयुङ्क्ते तत्र पश्यतु अनित्यशब्दः इति शब्दे अनित्यत्वं तु वाक्येन स्पष्टमेव आगतं कल्पनीयं किमपि नास्ति अथवा इदं तु वार्तिककारः उदाहरणपर्यन्तं साधनं प्रयुङ्क्ते इति तु जातं वार्तिककारः उदाहरणपर्यन्तं साधनं प्रयुङ्क्ते इति तु जातम् अनित्यशब्दः इति परमतेन स्थित्वा उदाहरणते इति उच्यते नहीं अनित्यशब्दः प्रतिज्ञा शब्दः अनित्यः मीमांसकानां मते एवं मीमांसकमते शब्दो नित्यः अनित्यशब्दः वादिना उच्यते तत्र किं भवति स्वीकर्तव्यमिति नास्ति किल सर्वत्र वार्तिककारकृते तदा सर्वत्र उदाहरणपर्यन्तं साधनम् इति तु सर्वत्र वार्तिककार अनित्यशब्दः इति न प्रयुङ्क्ते तदा नास्ति इति वार्तिककारपरामर्शात् स्वमतम् अनुक्त्वा परमतम् उच्यते इति परन्तु परमतस्य अनुवादः अत्र अवयवप्रकरणे तु परमतमपि भवति किल स्वसिद्धान्तः इति तु नास्ति परन्तु अयं वदति यत् कृतकं तत् अनित्यं यथा घटादि कृतकश्च शब्दः तस्माद् अनित्यः इति उदाहरण प्रभृति प्रयोक्तव्यम् अथवा एवमपि अन्यून अधिकमेव साधनम् अन्यून अधिकमेव अन्यूनम् अनधिकं न्यूनञ्च तत् अधिकञ्च न्यूनाधिकं न्यूनञ्च तत् अधिकञ्च न्यूनाधिकं न न्यूनाधिकम् अन्यूनाधिकम् इदं न्यूनमपि नास्ति अधिकमपि नास्ति तत्र भाष्यकारस्य वचनं प्रदर्शयति यत् कर्म तत् फलवत् उदाहरणं पश्यतु यत् कर्म तत् फलवत् होमोपि कर्म उपनयवाक्यं तेनापि तत् फलवता भवितव्यम् इदं निगमनवाक्यम् अतः भाष्यकारः उदाहरण प्रभृति प्रयुज्य प्रदर्शितवान् वार्तिककारस्तु उदाहरणपर्यन्तं प्रयुज्य प्रदर्शितवान् इति उच्यते तत्र एतस्मिन् विषये तु विशिष्टाद्वैतिनाम् अभिप्रायः नियमः नास्ति इति नियमः नास्ति कति वाक्यानि प्रयोक्तव्यानि इति नियमः नास्ति भाष्यकारैः जिज्ञासाधिकरणे पञ्चवाक्यानि प्रयुक्तानि कुत्रचित् तथा न प्रयुक्तानि तत्र तु एवम् उच्यते समयबन्धानुसारेण प्रथमतः समयबन्धः क्रियते वादिभिः मध्यस्थस्य पुरतः वयम् एवं वदामः एतावत् कालपर्यन्तं तत्र विचारं कुर्मः एतावत् कालपर्यन्तं विचारं कुर्मः इत्यादिकं तत्र वयं तत्र वदामः किल तत्र तु समयबन्धः अत्र प्रतिज्ञा हेतुः इति एतद्वयम् उच्यते चेदलम् अथवा अवयवत्रयं वक्तव्यम् इत्यादिकं तु यथा पूर्वं निर्णीयते मध्यस्थस्य पुरतः तथा भवितव्यम् इति तेषाम् आशयः अस्तु प्रतिज्ञादोषाः प्रत्यक्षविरोधादयः अप्रसिद्धविशेषणत्वादयश्च वार्तिके एव प्रपञ्चिताः तत्र प्रतिज्ञादोषाः भवन्ति प्रतिज्ञाविरोधः इत्यादि दोषाः केते अप्रसिद्धविशेषणत्वादयः अप्रसिद्धविशेषणत्वं नाम वेदाः सर्वज्ञकर्तृकाः इति उच्यते वेदाः पक्षः सर्वज्ञकर्तृकत्वं साध्यम् इति मन्यताम् तत्र सर्वज्ञकर्तृकत्वरूपविशेषणम् अप्रसिद्धम् ईश्वरः एव न सिद्धश्चेत् सर्वज्ञोऽपि न सिद्धश्चेत् सर्वज्ञकर्तृकाः वेदाः इति साधनम् अप्रसिद्धविशेषणम् इति उच्यते प्रतिज्ञादोषाः प्रत्यक्षविरोधादयः अप्रसिद्धविशेषणत्वादयश्च वार्तिके प्रपञ्चिताः इतः परं हेत्वाभासाः तत्र हेत्वाभासानां विषये न्यायवार्तिके टीकायां बहु उक्तमस्ति प्रायः 90 हेत्वाभासाः वार्तिके उक्ताः इति श्रूयते टीकाकारैः वाचस्पतिमिश्रैः तत्र 80+ हेत्वाभासाः उक्ताः अर्वाचीनैस्तु किं कृतं सर्वं पञ्चहेत्वाभासाः इति न्यायसूत्रेषु पञ्चहेत्वाभासाः उक्ताः वैशेषिकदर्शने तु 3 हेत्वाभासाः उक्ताः सूत्रे असिद्धः इति किञ्चित् सूत्रमस्ति अनपदेशः इति किमपि सूत्रमस्ति न स्मरामि
इदं तु प्रसिद्धं वाक्यमस्ति विरुद्धासिद्ध संदिग्धम् अलिंगं काश्यपो ब्रवीत्। काश्यपः नाम कणादः वैशेषिक दर्शनस्य कर्ता। विरुद्ध असिद्ध संदिग्धं विरुद्धः हेत्वाभासः असिद्धो हेत्वाभासः संदिग्धः हेत्वाभासः। वैशेषिक सूत्रे संदिग्धश्च अनपदेशः इत्यस्ति। अस्तु तत्र त्रयो हेत्वाभासः कथितः। तत्र एते तु बहवः हेतुदोषाः सन्ति इति वदन्ति। असिद्धिः अनैकान्तिकत्वं बाधकत्वं चेति त्रयः हेत्वाभासाः हेतुदोषाः। अत्र स्वारस्यमस्ति बाधकत्वं नैयायिकोक्तम् अत्र नोच्यते। अत्र अवान्तर प्रभेदाः अत्र उच्यमानाः न्यायग्रन्थेषु न सन्ति। अतः इदं प्रकरणं मुख्यं भवति। असिद्धिः अनैकान्तिकत्वं नाम व्यभिचारः, बाधकत्वं नाम विरोधः। बाधकत्वं नाम बाधदोषः नास्ति, विरोधः। तत्र असिद्धिः पंचधा वार्तिकानुसारेण। बुद्धः धर्माधर्मवेदी सर्वज्ञत्वात् इति उच्यते बौद्धेन। बुद्धः धर्माधर्मवेदी सर्वज्ञत्वात् इत्युक्तौ स्वरूपासिद्धिः। स्वरूपासिद्धिर्नाम पक्षे हेतुर्नास्ति इति न, हेतुरेव असिद्धः। नैयायिकैः हेत्वप्रसिद्धिः इत्युच्यते किल, सैव एतैः स्वरूपासिद्धिः इत्युच्यते। हेतुरेव असिद्धः, सर्वज्ञत्वम् असिद्धम्। सर्वज्ञत्वम् इति किञ्चित् नास्ते वस्तु। पश्यन्तु, एतादृशवाक्यानि ईश्वर अनङ्गीकारं ज्ञापयन्ति। तत्र बुद्धः सर्वं चक्षुषा वेत्ति इति धर्मकीर्तिना अनुमानं कृतमस्ति। बुद्धश्चक्षुषा सर्वं वेत्ति इति धर्मकीर्तेः अनुमानं। बुद्धः सर्वं साक्षात् करोति इति। यथा वयं नाम आस्तिकाः भगवान् सर्वं साक्षात् करोति इति वदामः, तद्वत् बुद्धः सर्वं साक्षात् करोति इति अनुमानं तत्र वर्तते न्यायबिन्दौ। तत्तु एतैः खण्डिते किल। अतः सर्वज्ञत्वमेव नास्ति इयं स्वरूपा सिद्धिः। सम्बन्धा सिद्धिः। वह्निः अदाहकः शीतत्वात्। वह्निः दाहकः न भवति शीतत्वात् इति। तत्र शैत्यस्य वह्नेश्च सम्बन्धः नास्ति। शैत्यं तु स्वरूपतः अप्रसिद्धं नास्ति। शैत्यं तु इदानीं सर्वैः अनुभूयते किल। शैत्यं तु नास्ति इत्येव न, शैत्यं तु किञ्चित् अस्त्येव, परन्तु वह्निना सम्बन्धः नास्ति। नैयायिकैः स्वरूपासिद्धिः इति यदुच्यते, यत् दूषणम् उच्यते, तदेव एतैः सम्बन्धासिद्धिः इत्युच्यते। अनन्तरं नन्वेवं समुद्रवृद्धौ चन्द्रोदयस्य हेतुत्वं न स्यात्। समुद्रस्य वृद्धिः भवति, तत्र चन्द्रोदयः हेतुः न भवति। उदयस्य समुद्रसम्बन्धाभावात् किल। चन्द्रः वर्धते, समुद्रः वर्धते, चन्द्रः उदेति। तत्र किं भवति, समुद्रवृद्ध्या चन्द्रोदयम् अनिमिनोति। समुद्रवृद्धिं प्रति एवं समीचीनं। समुद्रवृद्धिं प्रति चन्द्रोदयः कारणं। तत्र समुद्रवृद्धिः अनुमीयते। चन्द्रोदयेन समुद्रवृद्धिः अनुमीयते। तत्र उदयस्य समुद्रसम्बन्धः नास्ति इति चेत् तत्रापि अस्ति। एककालसम्बन्धः वर्तते। एकस्मिन्नेव काले उभयमपि वर्तते। समुद्रवृद्धिः भवति, चन्द्रोदयो भवति। यदा हि चन्द्रस्य नभो मध्ये स्थितिं दृष्ट्वा नभो मध्ये 15 नाडिका अतिक्रांता समुद्रवृद्धिः अनुमीयते, तदा कथं। तत्रापि परस्पर असम्बन्धात् उभयो परम्परा सम्बन्धात् उभयो अदोषः। तत्र वदति चन्द्रः यदा उदेति तदानीं समुद्रवृद्धिः अनुमीयते चेत्, समुद्रवृद्धिः अनुमीयते चेत् तदानीम् एककालीनत्व सम्बन्धः वर्तते। यदा तु 15 नाडिका अतिक्रांता समुद्रवृद्धिः अनुमीयते। चन्द्रः मध्ये नभो मध्ये आगतः, चन्द्रस्य उदयः नास्ति, चन्द्रः नभो मध्ये आगतः, तदानीम् अयं चिन्तयति, अयम् अनुमिनोति, चन्द्रः नभो मध्ये आगतः, तर्हि 15 नाडिकाः गताः उदयात्, 15 नाडिकातः पूर्वं समुद्रवृद्धिः अभवत् इति अनुमिनोति। एवं किल। तत्र कथं, तत्र परम्परा सम्बन्धः वर्तते। तत्र चन्द्रद्वारा परम्परा सम्बन्धः तत्रापि वर्तते। अस्य चन्द्रस्य उदयेन साकं सम्बन्धः।
सोदय समानकालीनत्वं सम्बन्धः। अयं चन्द्र इदानीं नभो मध्ये वर्तते, तस्य उदयः 15 नाडिकातः पूर्वं जातः, तस्य उदयः 15 नाडिकातः पूर्वं जातः। तस्मिन् काले वृद्धिः जाता। एककालीनत्वं नास्ति चेदपि सोदय समानकालीनत्वं वर्तते इति। न हि साक्षात् सम्बन्ध एव तत्र सर्वत्र आश्रीयते, साक्षात् सम्बन्ध एव सर्वत्र भवति इति निर्बन्धः नास्ति। साक्षात् सम्बन्ध एव सर्वत्र भवति इति निर्बन्धः नास्ति। कुतः इति चेत् यद्धि येन साक्षात् प्रणाड्या वा यद्धि येन साक्षात् प्रणाड्या वा केनापि सम्बन्धेन नियतं तत् तस्य तथैव अनुमापकं भवति इति दर्शितमेव एतत्। अवगम्यते वा? यत् साक्षात् सम्बन्धः कुत्रचित् भवति, तत्र साक्षात् सम्बन्धः कुत्रचित् भवति, कुत्रचित् परम्परा सम्बन्धः भवति इति। केनापि सम्बन्धेन नियतं, केनापि सम्बन्धेन व्याप्तं तत् तस्य तथैव अनुमापकं, तेनैव सम्बन्धेन अनुमापकं भवति किल। तत् अत एव वैशेषिकसूत्रे संयोगी समवायी इति सूत्रमस्ति। एकार्थ समवायी च लैंगिकम् इति सूत्रं, वैशेषिकसूत्रं। तत्र एकार्थ समवायी इति शब्दः प्रयुक्तः, परम्परा सम्बन्धोऽपि प्रयुक्तः। तत्र लैंगिकं नाम अनुमानम् इत्यर्थः। तेन यादृश सम्बन्धः हेतोः वादिना दर्शितः, हेतोः यादृश सम्बन्धः वह्निना वादिना दर्शितः, तद् असिद्धौ दोषः भवति। सः सम्बन्धः नास्ति चेत् दोषः, अन्यथा दोषः न भवति। एवं किल। इदानीं समुद्रवृद्धिः चन्द्रोदयेन अनिमीयते चेत् तत्र यः सम्बन्धः तत्र व्याप्तिनियामकः उक्तः, येन सम्बन्धेन व्याप्तिर्भवति इति वादी वदति। तेन सम्बन्धेन यदि हेतुः साध्यं, तेन सम्बन्धेन हेतुः यदि पक्षे नास्ति तदानीं सम्बन्धः सिद्धिः दोषः, सम्बन्धः सिद्धिः दोषः, अन्यथा दोषः नास्ति इति। अनन्तरं गोशब्दः सास्नादिमद्वचनः गोशब्दत्वात् इति व्यतिरेका सिद्धिः। गोशब्दः सास्नादिमद्वचनः गोशब्दत्वात् इत्यत्र व्यतिरेका सिद्धिर्दोषः। न हि धर्मी व्यतिरेकेण गोशब्दत्वं नाम किञ्चिदस्ति। गोशब्दः सास्नादिमद्वचनः गोशब्दत्वात् इति वदति, तत्र व्यतिरेका सिद्धिः, व्यतिरेकस्य असिद्धिः। गोशब्दं विहाय गोशब्दत्वम् इति किञ्चित् नास्ति। अनारब्धे तु गोशब्दे गोशब्दत्वं कथं भवेत्? वार्तिकं। गोशब्दत्वम् इति काचन जातिः नास्ति। शब्दः नित्यः, शब्दः नित्यः इति वदन्ति। शब्दे शब्दत्व जातिरस्ति, गोशब्दत्वम् इति जातिः नास्ति एतेषां मते। कुतः इति चेत् गकारः औकारः विसर्जनीयाः। गौः इत्यत्र कः शब्दः इति पृष्टं भाष्ये। गकार औकार विसर्जनीयाः इति भगवान् उपवर्षः इति भाष्यकारः उक्तवान्। एते शब्दाः क्रमेण भवन्ति वा इति चेत् न। शब्दस्तु नित्यः, वर्णाः नित्याः, पदानि च नित्यानि एतेषां सिद्धान्ते। अतः तथा वक्तुं न शक्यते। न शब्दः अनित्यः इति पक्षेपि एते त्रयः अपि वर्णाः एकस्मिन् काले न सन्ति किल। प्रथमतः गकारः उच्चार्यते, अनन्तरम् औकारः उच्चार्यते, अनन्तरं विसर्जनीयः उच्चार्यते। तर्हि एते त्रयः वर्णाः एकस्मिन् काले न सन्ति चेत् गोशब्दत्वम् अत्र अस्ति इति कथं वक्तुं शक्यते? भाष्यकारः पृच्छति। इदं वार्तिकम्, अग्रे आगमिष्यति। इदं गोशब्द न हि धर्मी व्यतिरेकेण गोशब्दत्वं नाम किञ्चिदस्ति, गोशब्दत्वं नाम किञ्चित् धर्मी व्यतिरेकेण नास्ति। अत्र धर्मी कः? धर्मी गोशब्दः, गोशब्दापेक्षया गोशब्दत्वम् इति किञ्चित् अधिकं नास्ति। अतः व्यतिरेका सिद्धिः, व्यतिरेकस्य असिद्धिः। अनन्तरम् आश्रया सिद्धिः। आकाशं नित्यम् अनवयवद्रव्यत्वात् इति उच्यते। आकाशं नित्यम् अनवयवद्रव्यत्वात् इत्युक्तौ
बौद्धः किं वदति अरे आकाशः इति कश्चन पदार्थः एव नास्ति ब्रह्मसूत्रेषु आकाशे च अविशेषादिति आकाशः एव नास्ति इति बौद्धानां मतं तर्हि बौद्धः सौत्रान्तिकः किं वदति आकाशो नास्ति इति वदति आवरणाभावः आकाशः इति बौद्धानां रीतिः तत्र आश्रयसिद्धिर्दोषः आकाशं नित्यम् अनवयवद्रव्यत्वात् अवयवरहितद्रव्यत्वात् इत्युक्तौ तत्र को दोषः भवति आश्रयसिद्धिर्दोषः भवति वायुः आकाशश्च अनित्यः मूर्तत्वादिति व्याप्त्यसिद्धिः वायुः आकाशश्च अनित्यः मूर्तत्वात् इति उच्यते तत्र व्याप्त्यसिद्धिः व्याप्तिः असिद्धा वायुः आकाशश्च अनित्यः मूर्तत्वात् इत्यत्र व्याप्तेः असिद्धिः मूर्तत्वस्य आकाशे व्याप्त्यभावात् एवं किल यत्र यत्र मूर्तत्वं तत्र तत्र अनित्यत्वम् इति वक्तुं न शक्यते यत्र यत्र मूर्तत्वं तत्र तत्र अनित्यत्वम् इति वक्तुं न शक्यते कुतः मूर्तत्वम् आकाशे नास्ति क्षन्तव्यं पुनः वदामि वायुः आकाशश्च अनित्यः इति वदति तत्र पक्षे एव आकाशे मूर्तत्वस्य अनित्यत्वेन व्याप्तिः नास्ति वायुः मूर्तपदार्थः स च अनित्यश्च नैयायिकमतरीत्या आकाशः नित्यः स च अमूर्तपदार्थश्च वायुः आकाश इति उभयम् अत्र पक्षीक्रियते वायुः आकाशश्चेति उभयं पक्षीक्रियते चेत् तत्र उभयत्रापि पक्षे इदं भवितव्यं किल अयं भवेत् किल वायौ उभयं वर्तते आकाशे उभयं नास्ति व्याप्त्यसिद्धिः इति पदं प्रयुज्यते पक्षे एव आकाशे तत्र मूर्तत्वस्य अनित्यत्वेन व्याप्तिर्नास्ति एतावता किं जातम् इति चेत् पञ्चधा असिद्धिः उक्ता स्वरूपासिद्धिः सम्बन्धासिद्धिः अनन्तरं व्यतिरेकासिद्धिः आश्रयासिद्धिः व्याप्त्यसिद्धिः एवं रीतिः न्यायग्रन्थेषु नास्ति अतः इदं नूतनम् इतः परम् अनैकान्तिकत्वम् इत्युक्ते तद्विविधं वर्तते सव्यभिचारं सत्प्रतिसाधनं च सत्प्रतिसाधनम् इति वा सत्प्रतिसाधनं पश्यन्तु सत्प्रतिसाधनं नाम सत्प्रतिपक्षः कुत्र स्थापितः तत्र पृथक् स्थापितः नैयायिकैः एतैः अनैकान्तिकत्वे प्रवेशितः अनैकान्तिकः सव्यभिचारः इति न्यायसूत्रं तत्र सत्प्रतिपक्षस्य प्रवेशः नास्ति सत्प्रतिपक्षस्तु प्रकरणसमः इति नैयायिकैः उच्यते सव्यभिचारं सत्प्रतिसाधनं च नित्यशब्दः मूर्तत्वात् इति वर्तते कर्मादिषु अनित्येषु अपि अमूर्तत्वस्य संभवात् व्यभिचारि अमूर्तत्वम् एवं किल शब्दो नित्यः शब्दः नित्यः मूर्तत्वात् इत्युक्तम् कुतः नित्यशब्दः इति प्रयुक्तं ज्ञायते शब्दो नित्यः इत्युक्तौ तत्र अवग्रहः वर्तते अनित्यः इति कश्चित् पठेत् अतः नित्यशब्दः इति पठितमस्ति वस्तुतः उद्देश्यवचनं पूर्वं विधेयस्य ततः परम् इत्येव अस्ति प्रथमतः शब्दस्य निर्देशः कर्तव्यः अनन्तरं नित्यत्वस्य निर्देशः कर्तव्यः तथापि एवं कृतमस्ति कर्मादिषु अनित्येषु अमूर्तत्वस्य संभवात् व्यभिचारी शब्दः नित्यः अमूर्तत्वात् इति अत्र तु एवं पठनीयम् अवग्रहः स्थापनीयः नित्यः शब्दः मूर्तत्वात् इति न पठनीयं शब्दः नित्यः अमूर्तत्वात् अमूर्तत्वं नित्यभिन्ने कर्मणि वर्तते अतः व्यभिचारी साध्यशून्ये हेतुरस्ति चेत् व्यभिचारः साध्यशून्ये हेतुरस्ति चेत् व्यभिचारः अप्रत्यक्षः वायुः द्रव्यत्वे सति अरूपत्वात् वायुः प्रत्यक्षो नास्ति द्रव्यत्वे सति अरूपत्वात् इति उच्यते अत्र प्राचीनाः सत्प्रतिपक्षस्थले संशयो भवति इति वदन्ति कथं पश्यतु वायुः अप्रत्यक्षः द्रव्यत्वे सति अरूपत्वात् इति अत्र वायुः प्रत्यक्षः महत्त्वे सति स्पर्शवत्वात् इति प्रतिसाधनं क्रियते प्रत्यनुमानं क्रियते वायुः वस्तुतः प्रत्यक्षः त्वमेव प्रत्यक्षं ब्रह्मासि इत्यस्ति किल नमस्ते वायो इत्यत्र वायुः प्रत्यक्षः नैयायिकास्तु वायुः अप्रत्यक्षः इति वदन्ति नवीनाः पुनः वायुः प्रत्यक्षः इत्येव वदन्ति
अस्तु वायुः अप्रत्यक्षः द्रव्यत्वे सति अरूपत्वादिति वदति अरूपत्वं रूपेपि अस्ति अरूपत्वं नाम रूपरहितत्वं रूपेपि अस्ति अतः द्रव्यत्वे सति इत्युक्ते द्रव्यं सत् यत् रूपरहितं तत् अप्रत्यक्षं भवति यथा आकाशम् इति वक्तुरभिप्रायः तदानीम् अन्यः वदति वायुः प्रत्यक्षः महत्त्वे सति स्पर्शवत्वात् इति वदति यत्र यत्र महत्त्वे सति स्पर्शवत्वं वर्तते तत्र प्रत्यक्षत्वं वर्तते घटपटादौ स्पर्शः वर्तते महत्त्वमपि वर्तते महत्त्वं नाम महत्परिमाणं महत्त्वे सति स्पर्शवत्वं कुत्र अस्ति घटपटादौ अस्ति तत्र प्रत्यक्षत्वं दृष्टं तर्हि एवं साधनद्वयं यः शृणोति तस्य तु संशयः भवति वायुः प्रत्यक्षो वा न वा संशयः भवति सप्रतिपक्षस्थले साध्यस्य संशयो भवति इति प्राचीनमतम् अनैकान्तिकत्वं सविविचाररूपम् इति उच्यते किल तत्रापि मते प्राचीनाः वदन्ति संशयः भवति इति अत एव सविविचारग्रन्थे संशयघटितलक्षणम् उक्तमस्ति तत्त्वचिन्तामणिकारेण प्राचीनास्तावत् अनैकान्तिकत्वस्थले व्यभिचारस्थले संशयो भवति इति वदन्ति वस्तुतः प्राचीनग्रन्थे भाष्ये ततः पूर्वं न्यायसूत्रे व्यभिचारस्थले केवलं साध्याभाववद्वृत्तित्वं नोक्तं साध्याभाववती च वर्तमानः सविविचारः इति साध्याभाववती वर्तमानः सविविचारः इति तैः नोक्तं साध्याभाववती च वर्तमानः सविविचारः इति तैः उक्तं वर्तते तर्हि तु किम् आयाति साध्यवद्वृत्तित्वात् साध्याभाववद्वृत्तित्वाच्च उभयसाहचर्यं गृह्यते चेत् संशयः एव भवति इदं साध्यवद् वा न वा इति संशयः भवति इति व्यभिचारविषयेपि तथैव वदन्ति ते भवतु अगृह्यमाणबलाबलत्वाद् उभयोः तत्र नैयायिकरीत्या वदामश्चेत् परामर्शद्वयं भवति कथम् अप्रत्यक्षत्वव्याप्य द्रव्यत्वविशिष्ट अरूपत्ववान् इति एकः परामर्शः प्रत्यक्षत्वव्याप्य महत्त्वविशिष्ट स्पर्शवत्ववान् इति अपरः परामर्शः कस्मिंश्चित् अपि परामर्शे तत्र बलं दुर्बलत्वं यदि ज्ञायते कस्मिंश्चिदपि परामर्शे दुर्बलत्वं यदि ज्ञायते तर्हि अन्यः परामर्शः स्वकार्यसाधकः भविष्यति कुत्रापि दुर्बलत्वं न ज्ञायते अप्रामाण्यं न ज्ञायते इति मन्यतां तर्हि संशयः एव भवति परस्परविरुद्धौ प्रत्यक्षत्व अप्रत्यक्षत्व रूपौ धर्मौ एकस्मिन् वायौ कथं सम्भवतः अतः संशयः एव भवति प्रत्यक्षो वा न वा ग्रन्थकारेण कृतो वार्तिके अस्ति किमिति अवयवविभागाः एवं वार्तिके अस्ति इयं रीतिः वार्तिके एव अस्ति वार्तिके अस्ति इति अगृह्यमाणबलाबलत्वात् नाम कुत्रापि प्रामाण्यनिश्चयोऽपि नास्ति अप्रामाण्यज्ञानमपि नास्ति तर्हि उभयं स्वकार्यसाधकं भवति तथा भवितुं नार्हति यदा परस्परविरुद्धधर्मो एकत्र न भवति किल तदा संशयः भवति तदेव वदति कश्चित् वाह न विरुद्धार्थं हेतुद्वयं तुल्यबलम् एकत्र सम्भवति तद्भावे वस्तुनि नित्यसंशयापत्तेः तत्र न विरुद्धार्थं हेतुद्वयं तुल्यबलम् एकत्र सम्भवति विरुद्धार्थं हेतुद्वयं तुल्यबलम् एकत्र सम्भवति तुल्यबलं हेतुद्वयम् एकत्र वर्तते त्वया उच्यते सर्वथा असङ्गतं प्रत्यक्षत्वव्याप्यवत्ता ज्ञानम् अप्रत्यक्षत्वव्याप्यवत्ता ज्ञानम् उभयमपि एकस्मिन् पक्षे सम्भवति इति कथं वक्तुं शक्यते तथा सति वस्तुनि नित्यसंशयापत्तेः सर्वदा संशयः स्यात् तत्र सर्वथा संशयः स्यात् विरुद्धार्थम् इत्युक्तं विरुद्धविषयकं विषयः विरुद्धः भवति तद्भावे वस्तुनि नित्यसंशयापत्तेः द्रव्यत्वे सति अरूपत्वम् अपरोक्ष अवभास अविरुद्धं द्रव्यत्वे सति अरूपत्वं भवति चेत् प्रत्यक्षत्वं न भवति इति कथं भवता किम् उच्यते द्रव्यत्वे सति अरूपत्वम् अस्ति अतः वायुः अप्रत्यक्षः इति भवता उक्तं तत्र उच्यते द्रव्यत्वे सति अरूपत्वं भवतु तावता प्रत्यक्षत्वं नास्ति इति कुतः उच्यते प्रत्यक्षत्वं भवितुमर्हति अनुमापयितुम् असामर्थ्यात् दौर्बल्यम् इदं दुर्बलं
प्रथम हेतुः दुर्बलः स्पार्शन अनुमानं तु अविरुद्धं बलवत् द्वितीय अनुमानं वर्तते किल वायुः प्रत्यक्ष महत्त्वे सति स्पर्शवत्वात् इदं स्पार्शन अनुमानम् इदम् अनुमानं तावत् अविरुद्धं बलवत् इति न तयोः तुल्यबलत्वं नास्ति अतः नास्ति सप्रतिसाधनो हेतुः इति इदम् उदाहरणरूपेण उक्तं कुत्रापि सप्रतिसाधनत्वं नास्ति इति वदन्ति ते तुल्यबलत्वं कुतः भवति विरुद्धार्थे सति तुल्यबलत्वं कदापि न भवति इति एतेषाम् आशयः उभयोर्मध्ये एकं दुर्बलम् अवश्यं भवत्येव समबलम् इति भवता उच्यते चेत् नित्यं संशयः एव भवति जैनमतं स्याद्वादः स्यात् पुरतः वर्तमानः तत्र जैनमतं स्वीकृतं स्यात् अतः नास्ति सत्प्रतिसाधनो हेतुः सत्प्रतिसाधनत्वम् इति कश्चन हेत्वाभासः नास्त्येव स वक्तव्यः तर्हि सविविचारोऽपि तर्हि न संशय हेतुः नित्यसंशयापत्ति प्रसंगादेव तर्हि सविविचारोऽपि त्यक्तव्यः नित्यसंशयः भविष्यति इति कृत्वा पर्वतः धूमवान् वह्नेः इति स्थलं तत्र अनैकान्तिकत्वम् उच्यते पर्वतः धूमवान् न वा इति संशयः भवति इति उच्यते अयं संशयः कदा भवति धूमवद्वृत्तित्वज्ञानं धूमाभाववद्वृत्तित्वज्ञानम् इति ज्ञानद्वयमपि वर्तते तत्र कुत्रापि न्यूनता न दृष्टा तुल्यबलत्वात् भवति इति वक्तव्यं तुल्यबलत्वं नास्त्येव इति भवान् यदि वदति तर्हि संशयः न भवति चेत् अनैकान्तिकत्व प्रभेदः सविविचारोऽपि दोषः न स्यात् नित्यसंशयापत्तिः यदि तुल्यबलत्वं स्वीक्रियते अनयोः ज्ञानयोः साध्याभाववद्वृत्तित्व ज्ञानयोः तुल्यबलत्वं यदि स्वीक्रियते तर्हि नित्यसंशयः स्यात् सत्यपि तस्य संशये हेतुत्वे प्रमाणान्तरेण निर्णय संभवात् न नित्यसंशयापत्तिः संशये हेतुत्वमस्ति तथापि प्रमाणान्तरेण निर्णयः संभवति संशय हेतुत्वं यद्यपि अस्ति तथापि प्रमाणान्तरेण निर्णयः भवितुमर्हति इति कृत्वा तत्र नित्यसंशयापत्तिः नास्ति प्रमाणान्तरेण इदं बलवती इति अस्माभिः निर्णीयते प्रमाणान्तरेण इदं दुर्बलम् इति निश्चीयते चेत् तर्हि अत्रापि सत्प्रतिपक्षस्थलेपि प्रमाणान्तरेण निर्णयः भवतु तदेव इदानीं तावत् अप्रामाण्यज्ञानं कुत्रापि नास्ति परामर्शद्वयमस्ति सत्प्रतिपक्षस्थले कुत्रापि अप्रामाण्यज्ञानं नास्ति चेत् संशयः भवति तुल्यबलत्वम् इदानीम् अस्ति प्रमाणान्तरेण तत् ज्ञानम् अप्रमाणम् इदं ज्ञानं प्रमाणम् इत्यादिकं ज्ञायते चेत् तर्हि किं भवति गच्छति निर्णयः भविष्यति तावत्पर्यन्तं संशयः सन्दिहानः एव अयं भवति तथा सति यत् प्रमाणान्तरविरुद्धं तस्य दुर्बलत्वात् इतरस्य बलीयत्वात् अतुल्यबलत्वम् इति चेत् तत्र तर्हि तु तुल्यबलत्वं न भवति यत् प्रमाणान्तरविरुद्धं तत् दुर्बलं यत् प्रमाणान्तरविरुद्धं न भवति तत् प्रबलम् इति ज्ञायते किल तर्हि तुल्यबलत्वे सति सत्प्रतिपक्षत्वम् इति कथं वक्तुं शक्यते तुल्यबलत्वे सति सत्प्रतिपक्षत्वम् इति कथं वक्तुं शक्यते इति चेत् तत्र केन उक्तं तुल्यबलत्वम् इति मया तुल्यबलत्वम् इति नोक्तं किन्तु अगृह्यमाण बलाबलत्वमात्रं बलाबलं तावत् अगृह्यमाणं न ज्ञातम् इति तथा हि उपपादयति पश्यतु स्थाणुत्वं पुरुषत्वं वा नावधारयति तस्य ऊर्ध्वत्वं संशये हेतुर्भवति स्थाणुर्नाम स्थाणु स्थाण्वाहुतिं जुहोति इत्यस्ति किल स्थाणुर्नाम वृक्षस्य तत्र अधोभागः इति कथनापेक्षया स्टेम् इति उच्यते किल स्टेम् इति भाषान्तरे उच्यते किल सः भागः स्कन्धः इति उच्यते स्कन्धः न स्थाणुर्नाम वृक्षस्य शाखादिकं गच्छति चेत् यो भागः तिष्ठति सः स्थाणुः तण्ड इति उच्यते किल यः स्थाणुत्वं पुरुषत्वं वा नावधारयति तस्य ऊर्ध्वत्वं संशये हेतुर्भवति यदि स्थाणुत्वं निश्चीयते निर्णीते तु अन्यतरस्मिन् रूपे संशयो निवर्तते स्थाणुत्व निश्चयः भवति स्थाणुत्वं निश्चितं भवति चेत् संशयः न भवति पुरुषत्वं निश्चितं चेदपि संशयः निवर्तते तथा यः वायोः अपरोक्षावभासं नावधारितवान्
यः वायोः प्रत्यक्षत्वं नावधारितवान् सः किं करोति पृथिव्यादिषु प्रत्यक्षत्वं प्रति स्पर्शवत्वं व्याप्यं पृथिव्यादिषु प्रत्यक्षत्वं व्याप्यं भवति स्पर्शवत्वं व्योमादिषु च अप्रत्यक्षत्वं व्याप्यम् अरूपत्वम् उभयमपि वायो वर्तते इति मत्वा तत्र सन्देग्धि प्रत्यक्षत्वं व्याप्यं स्पर्शवत्वं पृथिव्यादिषु दृष्टं तत् अत्र अस्ति अप्रत्यक्षत्वं व्याप्यम् अरूपत्वं व्योमादिषु दृष्टं तदपि अत्र पश्यति तदानीं सन्देग्धि प्रमाणान्तरेण निर्णये सति निवर्तते इति प्रमाणान्तरेण निर्णयः अस्य भवति तस्मात् सत्प्रतिसाधनम् अपि सविचारवत् संशयहेतुः इति अत्र पश्यतु कश्चन विशेषः प्रमाणान्तरेण निर्णये सति इति वदति प्रमाणान्तरेण निर्णये सति इति नाम अरूपत्वं द्रव्यत्वे सति अरूपत्वम् अप्रत्यक्षत्व साधकं न भवति इति अनन्तरं निर्णयति सः कथं द्रव्यत्वे सति अरूपत्वम् आत्मनि अस्ति द्रव्यत्वे सति अरूपत्वम् आत्मनि अस्ति आत्मा प्रत्यक्षः किल तथा च भाष्यकारः वदति पश्यतु यत् कर्म तत् फलवत् होमोऽपि कर्म तेनापि फलवता भवितव्यम् इति एकः साधनप्रकारः भाष्यकारेण उक्तः सत्प्रतिपक्षं तत्र स्थापयति पश्यतु उपरते कर्मणि द्रव्याणां तत्संयोगानां च द्रव्यान्तरं फलं दृष्टमिति द्रव्यमपि फलवत् स्यात् इति प्रतिसाधनं ब्रुवन् सत्प्रतिसाधनत्वमपि दूषणं दर्शयति इति अयम् उपरते कर्मणि वदति कर्म उपरतं कर्म कृतम् अस्माभिः तदनन्तरं द्रव्याणां नाम वस्तूनां तत्संयोगानां च पटादिरूपं कर्म तत्र व्याख्याने सम्यक् लिखितं पश्यन्तु तत्र किम् उक्तमस्ति कश्चन तन्तुवायः पटं निर्माति सः कर्मणि व्यापृतः तद् स्थापयति हस्तं स्थापयति तदानीमपि तन्तवः तन्तुसंयोगाश्च फलजनकाः भवन्ति वा न वा सर्वं कृतवान् वेगेन कार्यं कृतम् अयं तु उपरतः तदनन्तरं किञ्चित् कालम् एवं मिशन् पश्यामः किल वयं तत्र प्रिण्टिङ्ग् मिशन् प्राचीनकाले प्रिण्टिङ्ग् मिशन् तत्र हस्तेन पादेन च चालनं क्रियते तत् स्थाप्यते चेदपि किञ्चित् कालं किमपि कृत्वा तत् प्रिण्ट् कृत्वा स्थापयति द्रव्यान्तरं फलं दृष्टमिति द्रव्यमपि फलवत् स्यात् भवता किं कृतं तत्र होमस्य फलवत्वं तेन साधितं यत् कर्म तत् फलवत् इत्युक्तं यत् कर्म फलवत् कर्मत्वात् होमस्य फलवत्वम् उक्तम् अनेन किम् उच्यते उपरते कर्मणि इत्यनेन होमस्य फलवत्वं भवता उक्तं प्रतिसाधनं किम् इति चेत् होमस्य फलवत्वाभावः उच्यते कर्मत्वात् होमः फलवान् परन्तु द्रव्यस्य फलवत्वं दृष्टमस्ति अन्यत्र द्रव्याणां तत्संयोगानां च फलवत्वं दृष्टम् अतः किं फलति फलाभावः कर्मणः सिद्ध्यति कर्म फलवत् कर्मत्वात् इत्युक्तौ कर्म फलरहितम् इति तत्र तन्तुदृष्टान्तेन उच्यते तेन कर्म फलवत् कर्मत्वात् इत्युक्तौ कर्म फलरहितम् इति उपरते कर्मणि इत्यनेन उपरत कर्मणि अन्यैः फलस्य दर्शनात् कर्म फलरहितम् इति सत्प्रतिसाधनं भाष्यकारेण प्रदर्श्यते स्पष्टमस्ति वा न वा इयं पंक्तिः कथं सत्प्रतिपक्षं वदति इति प्रश्नः भवेत् तदर्थमहं वदामि पक्षः होमः अथवा कर्म वा फलवत्वं साध्यं कर्मत्वं हेतुः प्रतिपक्षः कः होमः न फलवान् उपरत कर्मणि द्रव्यादिभिः फलदर्शनात् प्रत्यनुमानं तस्मात् सोपि संशय हेतुः अवगतं वा इतः परम् असाधारणम् इति विषये उच्यते श्वः पश्यामः।
ॐ